इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्तसेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी विश्वाय खाद्यपोषण सुरक्षां सुनिश्चेतुम् आधुनिक नवाचार प्रौद्योगिक्याः सह कृषकाणां सशक्तीकरणं प्रतिपादितवान्। बिपरजॉय इत्याख्यः चक्रवातः निरन्तरं दौर्बल्यम् अध्यगच्छति। उसहेव उत्तर गुजरातस्य दक्षिण राजस्थानस्य च विविध क्षेत्रेषु भीषण वृष्टिपातस्य सम्भावना अस्ति। कश्मीरे सुरक्षाबलैः कुपवाड़ा जनपदस्य जुमागुंड क्षेत्रे पञ्चातंकिनः मारिताः। अपि च प्रधानमन्त्री नरेन्द्रमोदी मंगलवासरतः समारब्धायां षड् दिवसात्मिकायां यात्रायां संयुक्तराज्य अमेरिकां मिस्रदेशं च सम्प्राप्स्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी विश्वाय खाद्यपोषण सुरक्षां सुनिश्चेतुम् आधुनिक नवाचार प्रौद्योगिक्या सह कृषकाणां सशक्तीकरणं प्रतिपादितवान्। हैदराबाद नगरे आयोजिते कृषिमन्त्रिणाम् उपवेशने भागं भजतः श्री G20 समूह देशानां प्रतिनिधीन् सह दृश्य संवाद माध्यमेन सम्बोधितवान्। देशस्य अनुभवं व्यक्तीकुर्वता प्रधानमन्त्रिणा उक्तं यत् भारतं मूलभूतस्तरात् भविष्यपर्यन्तं प्रौद्योगिक्याः पशुकृषेः च प्रवर्धनस्य नीतिम् अनुसरति। भारतस्य कृषकाः अधुना कृत्रिम उर्वरकाणां प्रयोगं न कुर्वन्ति इति सः अवदत्। अत्रत्याः कृषकाः मृदा संरक्षणस्य जैविक उर्वरक संवर्धनस्य प्रौद्योगिक्याः च बृहत् परिमाणेन उपयोगं कुर्वन्ति। सः अवदत् यत् भारतीय कृषकैः सौर ऊर्जा मैत्रीपूर्ण सम्पदा च कृषिकार्याय उपयुज्यते। अन्तराष्ट्रिय स्थूलान्न वर्षस्य उल्लेखं कुर्वन् प्रधानमन्त्रिणा उक्तं यत् स्थूलान्न सामान्यतया स्वास्थ्याय लाभप्रदं भवति। भारतेन उत्कृष्टानुसन्धान प्रौद्योगिकीनां केन्द्रेष् स्थूलान्नस्य एकं संस्थानं संस्थाप्यते। सः उत्तम मृदा स्थितिम् अन्याभ्यासान् स्वीकर्तुं च सबलं प्रोक्तवान्। प्रधानमन्त्री नरेन्द्रमोदी सतत समावेशी वैश्विक खाद्य सुरक्षायै सम्मिलित दृष्टिकोणमधिकृत्य प्रतिनिधीन् विचार विमर्शौ कर्तुम् अपि प्रेरितवान्। G20 समूह देशानां कृषिमन्त्रिणां प्रवर्तमानस्य उपवेशनस्य द्वितीय दिवसे भविष्यमाणयोः विचार विमर्शयोः कार्यकारि समूहस्य विचारान् अधिकृत्य अपि चर्चा भविष्यति। इदम् उपवेशनं श्वः अपि भविष्यति। अस्मिन् उपवेशने 200 प्रतिनिधि सदस्याः आमन्त्रित देशानां कृष्यानुसन्धानस्य च सर्वाणि अन्ताराष्ट्रिय संघटनानि अपि भागं गृह्णन्ति। बिपरजॉय इत्याख्यः चक्रवातः निरन्तरं दौर्बल्यम् अध्यगच्छत्, उत्तर दिशं प्रति वर्धते। अनेन आगामिषु 24-तः 48 होराभ्यन्तरं स्थानीय वातावरणे प्रभावः द्रष्टुं शक्यते। अस्मात् कारणात् उत्तर गुजरातस्य दक्षिण राजस्थानस्य च विविध क्षेत्रेष् भीषण वृष्टिपातस्य सम्भावना अस्ति। भारतीय ऋतु विज्ञान विभागानुसारि कच्छ, देवभूमि द्वारका, जामनगर, मोरबी चेत्यादिष् जनपदेष् 41-तः 160 किलोमीटर प्रतिहोरामितस्य वेगेन वायु प्रवहिष्यति। अनेन सह झंझावातस्य भीषण वृष्टेः च सम्भावना अस्ति। कश्मीरे सुरक्षाबलैः सह अर्धरात्रौ जातायां गोलिकाप्रहारस्य घटनायां 5 मारिताः। इयं घटना उत्तर कश्मीरस्य कुपवाड़ा जनपदस्य जुमागुंड क्षेत्रे नियंत्रण रेखायां संयुक्त सुरक्षाबलानां आतंकिनां च मध्ये जाता। अवधेयं यत् कुपवाड़ा आरक्षिबलेन प्रदत्तायाः विशिष्ट सूचनायाः आधारे इदं संघर्षं जातम्। सहैव अधुनापि अस्मिन् क्षेत्रे अन्वेषणाभियानं प्रवर्तते। प्रधानमन्त्री नरेन्द्रमोदी मंगलवासरतः समारब्धायां षड् दिवसात्मिकायां यात्रायां संयुक्तराज्य अमेरिकां मिस्रदेशं च सम्प्राप्स्यति। स्व अमेरिका यात्रावधौ श्रीमोदी अस्य मासस्य 21 दिनांके न्यूयॉर्क नगरे संयुक्तराष्ट्र मुख्यालये अन्ताराष्ट्रिय योग दिवसस्य समारोहस्य नेतृत्वं विधास्यति। तदनन्तरं प्रधानमन्त्री वॉशिंगटन डीसी नगरं गमिष्यति, यत्र अग्रिमे दिवसे व्हाइट हाउस इत्यत्र तस्य औपचारिकं स्वागतं भविष्यति। तत्र श्रीमोदी राष्ट्रपति जो बाइडेन इत्यनेन सह चर्चां विधास्यति। राष्ट्रपति बाइडेन, प्रथम महिला डॉ जिल बाइडेन च
सायंकाले प्रधानमन्त्रिणः नरेन्द्रमोदिनः सम्माने राजकीय रात्रिभोजस्य आयोजनं करिष्यतः। अमेरिकायाः संसदः प्रतिनिधिसभाध्यक्षः केविन मैकार्थी, सीनेट सभाध्यक्षः चार्ल्स शूमर इत्येतौ समेत्य कांग्रेस इति अमेरिकायाः संसदः नेतृणां निमन्त्रणे प्रधानमन्त्री नरेन्द्रमोदी अमेरिकायाः संसदि संयुक्त अधिवेशनं सम्बोधयिष्यति। स्वयात्रायाः द्वितीय चरणे श्रीमोदी अस्य मासस्य चतुर्विंशति दिनांके काहिरा नगरं सम्प्राप्स्यति। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी अस्य मासस्य एकविंशति दिनांके न्यूयॉर्कस्थे संयुक्तराष्ट्रमुख्यालये नवमान्तराष्ट्रिय योग दिवस समारोहे भागं ग्रहीष्यति। प्रधानमन्त्री अस्मिन् अवसरे योगसत्रस्य नेतृत्वं विधास्यति। एकस्मिन् ट्वीट सन्देशे संयुक्तराष्ट्रमहासभायाः सप्तसप्ततितमाध्यक्षः साबा कोरोसी श्रीमोदिनम् अतिरिच्य अस्मिन् कार्यक्रमे सम्मिलितं भवितुं स्वकीय प्रशंसाम् अपि व्यक्तीकृतवान्। प्रधानमन्त्री नरेन्द्रमोदी उक्तवान् यत् योगः शरीराय मस्तिष्काय च लाभदायकः भवति, सहैव अयं शक्तिम् आयामं शान्तिं च वर्धयति। श्रीमोदी अद्य ट्वीट सन्देश श्रृंखलायां योगं स्वजीवन भागरूपेण स्वीकरणाय, स्वस्वास्थ्यं समेत्य शान्तिं प्रवर्धनाय च जनान् आहूतवान्। श्रीमोदिना योगस्य विभिन्नानां आसनानां दृश्य श्रव्य सामग्र्याः विमोचनमपि कृतम्। प्रधानमन्त्री उक्तवान् यत् योगः उत्तम स्वास्थ्याय, प्रतिरोधक क्षमता वर्धनाय च समग्रं विश्वं संयोजयति। संयुक्तराष्ट्रमहासभायाः अध्यक्षस्य एकस्मिन् ट्वीट सन्देशस्य प्रतिक्रियारूपेण प्रधानमन्त्री उक्तवान् यत् सः संयुक्तराष्ट्रस्य मुख्यालये अन्ताराष्ट्रिय योग दिवस समारोहे संयुक्तराष्ट्रमहासभायाः अध्यक्षं मेलितुम् उत्सुकः अस्ति। कनाडायां ह्यः ट्रकयान बसयानयोः मध्ये जाते परस्पर संघट्टे न्यूनातिन्यूनाः 15 जनाः मारिताः, अन्ये 10 जनाः च व्रणिताः अभवन्। बसयाने 25 जनाः आसन्, येषु सर्वाधिकाः वृद्धजनाः आसन्। कनाडायां जाता इयं दुर्घटना वर्तमानस्य सर्वाधिका भीषण दुर्घटना कथ्यते। आरक्षिबलैः प्रोक्तं यत् इयं दुर्घटना मनीटोबायां कारबेरी नगरस्य पार्श्वे द्वयोः प्रमुखमार्गयोः जाता। आरक्षिबलैः प्रोक्तं यत् द्वयोः यानयोः चालकौ जीवितौ स्तः, यद्यपि तौ अस्यै घटनायै स्वकीय दायित्वं न स्वीकृतवन्तौ। प्रधानमन्त्रिणा जस्टिन ट्रूडो इत्यनेन एकस्मिन् ट्वीट सन्देशे मृतकानां परिजनेभ्यः संवेदना व्यक्तीकृता। प्रधानमन्त्री नरेन्द्रमोदी अस्य मासस्य 18 दिनांके आकाशवाण्यां मन की बात इति कार्यक्रमे देश विदेशानां जनै सह स्वविचारान् ख्यापयिष्यति। एतस्य मासिक कार्यक्रमस्य अयं हि 2-अधिकैकशततमः अंकः भविष्यति। श्रीमोदिना मन की बात कार्यक्रमाय नागरिकेभ्यः परामर्शाः आमन्त्रिताः। श्रीमोदिना एकस्मिन् ट्वीट सन्देशे उक्तं यत् नागरिकेभ्यः परामर्श स्वीकरणं सदैव सुखकरं भवति। जनाः नमो ऐप इति चरिष्णुतन्त्रे माई गोव इत्यत्र च स्वीय परामर्शान् प्रदातुं शक्नुवन्ति अथवा 1800117800 इत्यत्र स्वीय सन्देशस्य ध्वन्यांकनम् अपि प्रेषयितुं शक्नुवन्ति। नेहरू मेमोरियल म्यूजियम एण्ड लाइब्रेरी सोसायटी इत्यस्य नाम परिवर्त्य अधुना प्रधानमन्त्री संग्रहालय लाइब्रेरी सोसायटी इति कृतमस्ति। रक्षामन्त्रिणः राजनाथसिंहस्य अध्यक्षतायां एमएनएमएमएल सोसायटी इत्यस्य एकस्मिन् उपवेशने नाम परिवर्तनस्य निर्णयः स्वीकृतः। अवधेयं यत् वर्तमानसमये राजनाथसिंहः एनएमएल सोसायटी इत्यस्य उपाध्यक्षः अस्ति। स्वीये सम्बोधने श्रीसिंहेन नाम परिवर्तनस्य प्रस्तावस्य स्वागतं कृतम्। यतो हि स्वीये नवीनरूपे इयं संस्था जवाहरलाल नेहरूता समारभ्य नरेन्द्रमोदी पर्यन्तं सर्वेषां प्रधानमन्त्रिणां योगदानं तस्याः सम्मुखं समागच्छत विभिन्न संघर्षान् च प्रदर्शितं करोति।